शुष्प्याय च फेन्याय च नमस्य गत्याय च प्रवाह्याय च प्रपक्षाय च नमः किलोशिलाय च क्षयणाय च नमः प्रपद्मिने च पुनस्करे च नमो गोष्ठ्याय च कृत्याय च नमस्तर्भ्याय च नेत्याय च नमः कात्याय च गह्वरे चाय च नमो हृदयाय च निवेश्याय च नमः सव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्याय च सूर्याय च नमः पर्ण्याय च पर्णशज्याय च नमो बहुरमाणाय च विद्महे च नमः खिदते च प्रखिदते च नमो वक्किरिजेभ्यो देवानागुं हृदयेभ्यो नमो विक्षेमकेभ्यो नमो विजिह्वद्भ्यो नमः निर्हतेभ्यो नमः निर्हतेभ्यः रामे अन्धसस्मते दरिद्रं नीललोहिता पुरुषाणामेषां पशूनां माभेर्मारं मुरेशान् किञ्चनावमतु राधे रुद्रशिवा तनो शिवा विश्वाः भेषजी कृष्णस्य भेषजी तया नो मृडजीवसे शिवागो रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरम् मृडानो रुद्रो तनो मयस्कृधि क्षयद्वीराय नमसा विधेमते छन्दगोष्ठमनुरायते प्रिकातगस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितौ पितरं मोदमातरं प्रियामानस्तनुवो रुद्रवीर्षः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषुरीर्षः श्रीरान्मानो रुद्रभामिको बधीर्हविष्वन्तो नमसा विधेमते आरात्रे गोघ्न उतौरुषघ्रे क्षयद्वीराय सुम्नमस्मे ते अस्तु अधिकदेव प्रोद्यथा जनः शर्म यच्छद्विवरः श्रुतङ्गर्तसदञ्युवानं मृगन्न भीममुपहत्नुभुद्रम् रुद्रे रुद्रस्तवानो अस्मन्निव पन्तु सेना रुद्रस्य हेतुर्वृणक्तपरित्वेषस्य दुर्मतिरघायो स्थिरा मघवद्भ्यस्तनुष्वमेभ्यस्तोकाय तनयाय मृडया